नमः श्रीरामभक्ताय अक्षविध्वंसनाय च नमो रक्षः पुरीदाः कारिणे वज्रधारिणे जानकी हृदयत्राणकारिणे कारिणे करुणात्मने सीताविरहतप्तस्य श्रीरामस्य प्रियाय च नमोऽस्तु ते महावीर रक्षास्माञ्जतः क्षितौ नमो ब्राह्मणदेवाय वायुपुत्राय ते नमः नमोऽस्तु रामभक्ताय गोब्राह्मणहिताय च नमोऽस्तु रुद्ररूपाय कृष्णवक्त्राय ते नमः अञ्जनीसूनवे नित्यं सर्वव्याधिहराय च नागयज्ञोपवीताय प्रबलाय नमोऽस्तु ते नमः श्रीरामभक्ताय अक्षविध्वंसनाय च नमो रक्षः पुरीदाः कारिणे वज्रधारिणे जानकी हृदयत्राणकारिणे कारिणे करुणात्मने सीताविरहतप्तस्य श्रीरामस्य प्रियाय च नमोऽस्तु ते महावीर रक्षास्माञ्जतः क्षितौ नमो ब्राह्मणदेवाय वायुपुत्राय ते नमः नमोऽस्तु रामभक्ताय गोब्राह्मणहिताय च नमोऽस्तु रुद्ररूपाय कृष्णवक्त्राय ते नमः अञ्जनीसूनवे नित्यं सर्वव्याधिहराय च नागयज्ञोपवीताय प्रबलाय नमोऽस्तु ते नमः श्रीरामभक्ताय अक्षविध्वंसनाय च नमो रक्षः पुरीदाः कारिणे वज्रधारिणे जानकी हृदयत्राणकारिणे कारिणे करुणात्मने सीताविरहतप्तस्य श्रीरामस्य प्रियाय च नमोऽस्तु ते महावीर रक्षास्माञ्जतः क्षितौ नमो ब्राह्मणदेवाय वायुपुत्राय ते नमः नमोऽस्तु रामभक्ताय गोब्राह्मणहिताय च नमोऽस्तु रुद्ररूपाय कृष्णवक्त्राय ते नमः अञ्जनीसूनवे नित्यं सर्वव्याधिहराय च नागयज्ञोपवीताय प्रबलाय नमोऽस्तु ते नमः श्रीरामभक्ताय अक्षविध्वंसनाय च नमो रक्षः पुरीदाः कारिणे वज्रधारिणे जानकी हृदयत्राणकारिणे
कारिणे करुणात्मने सीताविरहतप्तस्य श्रीरामस्य प्रियाय च नमोऽस्तु ते महावीर रक्षास्माञ्जतः क्षितौ नमो ब्राह्मणदेवाय वायुपुत्राय ते नमः नमोऽस्तु रामभक्ताय गोब्राह्मणहिताय च नमोऽस्तु रुद्ररूपाय कृष्णवक्त्राय ते नमः अञ्जनीसूनवे नित्यं सर्वव्याधिहराय च नागयज्ञोपवीताय प्रबलाय नमोऽस्तु ते नमः श्रीरामभक्ताय अक्षविध्वंसनाय च नमो रक्षः पुरीदाः कारिणे वज्रधारिणे जानकी हृदयत्राणकारिणे कारिणे करुणात्मने सीताविरहतप्तस्य श्रीरामस्य प्रियाय च नमोऽस्तु ते महावीर रक्षास्माञ्जतः क्षितौ नमो ब्राह्मणदेवाय वायुपुत्राय ते नमः नमोऽस्तु रामभक्ताय गोब्राह्मणहिताय च नमोऽस्तु रुद्ररूपाय कृष्णवक्त्राय ते नमः अञ्जनीसूनवे नित्यं सर्वव्याधिहराय च नागयज्ञोपवीताय प्रबलाय नमोऽस्तु ते नमः श्रीरामभक्ताय अक्षविध्वंसनाय च नमो रक्षः पुरीदाः कारिणे वज्रधारिणे जानकी हृदयत्राणकारिणे कारिणे करुणात्मने सीताविरहतप्तस्य श्रीरामस्य प्रियाय च नमोऽस्तु ते महावीर रक्षास्माञ्जतः क्षितौ नमो ब्राह्मणदेवाय वायुपुत्राय ते नमः नमोऽस्तु रामभक्ताय गोब्राह्मणहिताय च नमोऽस्तु रुद्ररूपाय कृष्णवक्त्राय ते नमः अञ्जनीसूनवे नित्यं सर्वव्याधिहराय च नागयज्ञोपवीताय प्रबलाय नमोऽस्तु ते नमः श्रीरामभक्ताय अक्षविध्वंसनाय च नमो रक्षः पुरीदाः कारिणे वज्रधारिणे जानकी हृदयत्राणकारिणे कारिणे करुणात्मने सीताविरहतप्तस्य श्रीरामस्य प्रियाय च नमोऽस्तु ते महावीर रक्षास्माञ्जतः क्षितौ नमो ब्राह्मणदेवाय
वायुपुत्राय ते नमः। नमोऽस्तु रामभक्ताय गोब्राह्मणहिताय च। नमोऽस्तु रुद्ररूपाय कृष्णवक्त्राय ते नमः। अञ्जनीसूनवे नित्यं सर्वव्याधिहराय च। नागयज्ञोपवीताय प्रबलाय नमोऽस्तु ते। नमः श्रीरामभक्ताय अक्षविध्वंसनाय च। नमो रक्षः पुरीदाः कारिणे वज्रधारिणे। जानकी हृदयत्राणकारिणे कारिणे करुणात्मने। सीताविरहतप्तस्य श्रीरामस्य प्रियाय च। नमोऽस्तु ते महावीर रक्षास्माञ्जतः क्षितौ। नमो ब्राह्मणदेवाय वायुपुत्राय ते नमः। नमोऽस्तु रामभक्ताय गोब्राह्मणहिताय च। नमोऽस्तु रुद्ररूपाय कृष्णवक्त्राय ते नमः। अञ्जनीसूनवे नित्यं सर्वव्याधिहराय च। नागयज्ञोपवीताय प्रबलाय नमोऽस्तु ते। नमः श्रीरामभक्ताय अक्षविध्वंसनाय च। नमो रक्षः पुरीदाः कारिणे वज्रधारिणे। जानकी हृदयत्राणकारिणे कारिणे करुणात्मने। सीताविरहतप्तस्य श्रीरामस्य प्रियाय च। नमोऽस्तु ते महावीर रक्षास्माञ्जतः क्षितौ। नमो ब्राह्मणदेवाय वायुपुत्राय ते नमः। नमोऽस्तु रामभक्ताय गोब्राह्मणहिताय च। नमोऽस्तु रुद्ररूपाय कृष्णवक्त्राय ते नमः। अञ्जनीसूनवे नित्यं सर्वव्याधिहराय च। नागयज्ञोपवीताय प्रबलाय नमोऽस्तु ते।